దశకం 41 ఛందస్సు ఉపజాతి. వ్రజేశ్వరः శౌరివచో నిశమ్య సమావ్రజన్నధ్వనిభీతచేతాః నిష్పిష్టనిశ్శేషతరుం నిరీక్ష్య కంచిత్పదార్థం శరణం గతస్త్వాం నిశమ్య గోపీవచనాదుదంతం సర్వేపి గోపా భయవిస్మయాంధాః त्वत्पात्पितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमीशो किं चान्दनो गौल्गुलवोऽथ वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतना मातनुथाः सुगन्धिं चित्रं पिशाच्या न हतः कुमारो चित्रं पुरैवा कथिशौरिणीदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् दिने दिनेऽथ प्रतिवृद्धलक्ष्मी रक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासमितः कथासङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन येह्येहि मामित्युपसार्य पाणिं त्वयीश किं किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं बतुलामलासीः निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कतमां न भेजे सतादृशः पाहि हरे गदान्मान् श्रीहरये नमः।